त्वया मन्यो शरदमारुजन्तो हर्षमाणासो रहिता मरुत्वः तिग्मेष वायुदानौजाना विप्रयन्तनयो अग्निगोपाः अग्निगैव मन्यो त्रिषदसहस्रसेनानेन सौगे हुतयेधि हत्वा यत्गोन् विभजस्ववेदोर्मानो विमगरो मृगस्वा सहस्वमन्यो विमात्मद्मे गणान् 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 यत्गो न उग्रन्ते पाण्डो नवागो वशे वयं नयसे गजत्वाम् एको नामसि मन्यवीदे अग्रतया वयं द्युमन्दं घोषं कुर्महे विजयकरेन्द्रयवाणप्रभोऽस्माकं मन्योऽधिपा भवेह प्रियन्ते नाम दोरे गृणीमसि विद्मातमुत्सं यत आभूता आभूत्यादजामजगदाय गदवो बिभर्षिभूतोत्तरम् कृत्वा नो मन्योतमे देवीमानधनस्य पुरोरसंसृजि संसृष्टन्दनामयो समागोतमस्मभ्यं दत्तामगो न च मन्यो भियन्ददानागदयत्वप्रासोपनिगयन्ता ॐ कद्गद्गाय प्रचेदसे मेलुष्टमायतव्यते ओचेमशन्तमोगदे यथा नो अदेजकर्पश्वेन गभ्यो यथा गवे यथा तोकाय गद्गयाम् यथा नो मितगो भगो नो यथा गद्गशिके तते यथा विश्वे सजोषसः गातपतिं मेधपतिं गद्गन्धयाज्वेषजाम् तच्छयो शुक्रमे महे यशुक्र एव सूर्यो गन्यमेव योजते श्रेष्ठो देवानां वसोः शन्नकगतगवते दुगम्येषाय मेष्ये निगभ्यो नागभ्यो वे अस्मे सोमश्रीमुदेमनां महेश्वरस्मिन्नं अणसोम भगवाधो मानवादयोजुहृन्दाम् आन इन्दो वाजे भजा यास्ते पुरां कृतस्मिन् धामन् तस्या मूर्धनाभूषन्ति सुमवे वेदाः। हॅलो हरिः ओम इदं विष्ट बसले का? चला बसा यजमान। Hello hello hello. प्यायला पाहिजे। इतकी बाटली कुठे गेली? कार्यकर्ते गुरुजी, कार्यकर्ते गुरुजी, पाण्याच्या बाटल्या दोन. श्री शतलक्ष्मी दोन सांगितले एकच दिले. स्वागतं देवदेवेश नमोते. किती कुर्वन् देवे मुजता किती कुर्वन् देवे आकल चलायचं बसे का यजमान. हॅलो हॅलो हरि ओम. इंद्रा इंदो मृतवते भवसमधुमतमः ऋतस्योनिमहतं स्वाहा. ॐ स्योनापुदेवानुव्यानिवेशने यच्छान शमदपद स्वाहा. ॐ अगोगेभ्यो तगोगेभ्यो गोगोगतेभ्यः सर्वेभ्यः सर्वेभ्यो नमः स्वरूपेभ्यः स्वाहा. ॐ अग्नाय वीतये गुणानो व्यदाते निमोदादते भगिष्य स्वाहा. ॐ अग्निं गुणेमहे होतागं विश्ववेदसम् अद्यज्ञदुकृतं स्वाहा. ॐ नमः शगमाय च पशुपतये च स्वाहा. ॐ यमाय तोमौ तृणत यमाय जूताभिः यमो यज्ञो गजचकृतो रोहितङ्कुर स्वाहा. ॐ असि वीरस भूगिपगारति असि दभगसोजमानयजते भोगरे वस स्वाहा. ॐ तयजताङ्गतयुवानमगन्नभिमुमत्मगां राजेर्यसवानो अनन्ते स्वाहा. ॐ असन्वन्ते स्वाहा. ॐ आकर्णेन देवयाजभुवनानि पश्यन् स्वाहा. ॐ यो गद्यो अग्नौ यो अप्सो यो पूर्णावे तस्मै गृहाय नमो स्वाहा. ॐ इमं मे वनषुधि हवा मध्याचमगृया त्वामवतिगाचके स्वाहा. ॐ जन्नो देवी गभीष्टयापो भवन्तु पीतये संयोगभिषवन्तु न स्वाहा. ॐ नमो भवाय जगदुगाय च स्वाहा. ॐ आनो नियुद्भिषतनेभ्यद्वगं सहद्गणेभ्योपयाह यज्ञं वायो अस्मिन्वने मादयद्वयूयं पादत्वद्भिदान स्वाहा. ॐ वातावार्भेजं तन्नो मयो युनो गदे प्रणायो यदाय स्वाहा. ॐ तमीशानन्दगततद्पदिं यन्मवासे भूमे वयं पूजानो यदावेदमृतवते स्वाहा. ॐ आप्याय त्वमे देवतो मगण्यां भवाय संगते स्वाहा. ॐ वयं सोमगते तव मनसनो विभगतः प्रजावन्तजेमहे स्वाहा. ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात् स्वाहा. ॐ अभिद्वा देवसवितयेशानं वागयानां सदावन्भागमीमहे स्वाहा. ॐ आदिप्रत्नसगतसोपदिवादयं प्रयोजिते दिवा स्वाहा. ॐ तव उग्राय भीमाय च स्वाहा. ॐ संसृष्टं नमभ्यं नमागुर्मद्मभ्यं भेददा. ॐ संसृष्टं नमभ्यं नमागुर्मद्मभ्यं ददागुर्मन्यो भेददानागुर्षितवप्रायदादोपनगयन्तां स्वाहा. ॐ संसृष्टं नमभ्यं समागुर्मद्मभ्यं ददागुर्मन्यो भेददानागुर्षितवप्रायदादोपनगयन्तां स्वाहा. ॐ संसृष्टनमभयं स्वाहा. ॐ संसृष्टनमभयं ॐ संसृष्टं धनमभयं समाकृतम् अस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां। ॐ संसृष्टं धनमभयं समाकृतम् अस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। ॐ संसृष्टं धनमभयं समाकृतम् अस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। धनमभयं समाकृतम् अस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। ॐ संसृष्टं धनमभयं समाकृतम् अस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। संसृष्टं धनमभयं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। ॐ संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। ॐ संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। ॐ संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। ॐ संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। ॐ संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। ॐ संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। ॐ संसृष्टं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। ॐ संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। समाकृतमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधानारुतजेषु तत्र पराजता सोपनिलयन्तां स्वाहा। विदासोमैः इन्द्रोक्तामदैः मित्रावरुणा अग्निर्मरुतसदा हविर्दाधाद आपः प्रोखिनीभिः औषधयो बर्हिषा तद्विर्वेद्या सोमो दीक्षया वष्टेध्मेन विष्णुर्यत्नेन वसवाज्येन आदित्या दक्षिणाभिः विश्वे देवा ऊर्जा पूषास्मगा कारिणा बृहस्पतिः परोधया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुः पादैः अहग्श्रद्धया स्वाहा। ॐ अग्निगजोभिः सविता सोमैः इन्द्रोक्तामदैः मित्रावरुणावाशिषा अङ्गसौरिष्णे अग्निभिः मरुसविधानाभ्याम् अपप्रोक्षणेभिः ओदयो बगीचा अतिथिगवेद्या सोमो दीक्षया तुष्टेग्मेण विष्णुयज्ञेन वसवाज्येन आदित्यदक्षिणाभिः विश्वे देवाभूजा पूषा स्वगा कागेन बृहस्पतिप्रबोधया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। सविदा स्तोमैः इन्द्रोक्तामदैः मित्रावरुणा वाशिषा आङ्गिरसोधिष्णैर्ग्निभिः वरदसुदहविर्धानाभ्याम् आपः प्रोक्षिणीभिः औषधयो बर्हिषा अतिदिर्वेद्या सोमो दीक्षया त्वष्टेध्मेन विष्णुर्यज्ञेन वसवाज्येन आदित्यादक्षिणाभिः विश्वे देवा ऊर्जा पूषास्मगा कारिणा बृहस्पतिः परोधया प्रजापतिर्गेथेन अन्तरिक्षं पवित्रेण वायुः पात्रैः अहग्श्रद्धया स्वाहा। ॐ अग्निगजोभिः सविता सोमैः इन्द्रोक्तामदैः मित्रावरुणा वाशिषा अङ्गिरसोधिष्णे अग्निभिः मरुतसदहविधानाभ्याम् अपप्रोक्षणेभिः ओषधयो बगीषा अतिथिगवेद्या सोमो दीक्षया तुष्टेग्मेण विष्णुयज्ञेन वसवाज्येन आदित्यदक्षिणाभिः विश्वे देवा ऊर्जा पूषा स्वगा कागेन बृहस्पतिप्रबोधया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। सविदास्तुमैः इन्द्रोक्तामतैः मितरावरुणा वाशिषा अङ्गिरथो धिष्णयैरग्निभिः व्रतसतो हविर्धानाभ्याम् आपः प्रोक्षिणीभिः ओषधयो बर्हिषा अतिदुर्वेद्य सोमो दीक्षया अष्टेध्मेन विष्णुर्यज्ञेन वसव आज्येन आदित्यादक्षिणाभिः विश्वे देवा ऊर्जा पूषास्मगाकारिणा बृहस्पतिः पुरोधया प्रजापतिर्द्युधेन अन्तरिक्षं पवित्रेण वायुः पात्रैः अहग् श्रद्धया स्वाहा। ॐ अग्निर्जुभिः सविता त्वमैः इन्द्रभुक्तामदैः मित्रभुग्नावाशिचा अङ्गिरसो अग्निभिः मग्धसुधानाभ्याम् अपपोषणेभिः ओषधयो भगिषा अतिथिगवेद्या सोमो दीक्षया तुष्टे यज्ञेन विष्णुयज्ञेन वसवाज्येन आदित्यदक्षिणाभिः विश्वे देवाभूजा पूषा स्वगा कागेन बृहस्पतिप्रचोदया प्रजापतिगेतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अगश्रद्धया स्वाहा। अग्निर्यजभिः सविदास्तोमैः इन्द्रोक्तामदैः मिद्रावरुणा वाशिजा आङ्गिरसोधिष्णयैरग्निभिः वरदसुदोहविर्दानाभ्याम् आपः प्रोक्षिणीभिः ओषधयो बर्हिषा अदितिर्वेद्या सोमो दीक्षया अष्टेध्मेन विष्णुर्यज्ञेन वसव आज्येन आदित्यादक्षिणाभिः विश्वे देवा ऊर्जा पूषास्मगाकारिणा बृहस्पतिरुद्गीतेन प्रजापतिरग्निर्थेन अन्तरिक्षं पवित्रेण वायुः पात्रैः अहगुश्रद्धया स्वाहा। ॐ अग्निगजुभिः सविता सोमैः इन्द्रभुक्तामदैः मित्राभुग्नां वाशिषा अङ्गिरसोधिष्णयैरग्निभिः मग्धसुधानाभ्याम् अपप्रोक्षणेभिः औषधयो भगिषा अदितिगवेद्या सोमो दीक्षया तुष्टे यज्ञेन विष्णुयज्ञेन वसवाज्येन आदित्यदक्षिणाभिः विश्वे देवावूर्जा पूषा स्वगा कागेन बृहस्पतिप्रचोदया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। यजभिः सविदास्तोमैः इन्द्रोक्तामदैः विद्रावरुणा वाशिजा आङ्गिरसोधिष्णैरग्निभिः मृतसुदोहविर्धानाभ्याम् आपः प्रोक्षिणीभिः औषधयो बर्हिषा अतिर्वेद्या सोमो दीक्षया त्वष्टेध्मेन विष्णुर्यज्ञेन वसव आज्येन आदित्यादक्षिणाभिः विश्वे देवा ऊर्जा पूषास्मगाकारिणा बृहस्पतिः पुरोधया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुः पात्रैः अहगुश्रद्धया स्वाहा। ॐ अग्निर्जुभिः सविता सोमैः इन्द्रभुक्तामदैः मित्राभुग्नावाशिषा अङ्गिरसोधिष्णयैरग्निभिः मधुसुधानाभ्याम् अपप्रोक्षणेभिः ओषधयो भगिषा अतिथिगवेद्या सोमो दीक्षया तुष्टेग्मेण विष्णुयज्ञेन वसवाज्येन आदित्यादक्षिणाभिः विश्वे देवा ऊर्जा पूषा स्वगा कागेन बृहस्पतिप्रचोदया प्रजापतिगुद्गीतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। धर्मशास्त्र सुद्धा मान्य करते म्हणजे त्या कळशावरती तुकाराम महाराज मायला म्हणून धर्मशास्त्र आधी तुकाराम महाराज म्हणतो तरी पण कसं मान्य करते म्हणजे तिथला इतिहासच आहे. तिथले पंडित लोक आहेत का म्हणजे घनपाटी चांगले चांगले हां चांगले चांगले घनपाटी सुद्धा मान्य करते. थकलास की नाही? थकलास म्हणून कुठल्या टी उद्या एक शांती बघा काय होतं. सामान असेल तर येड्या, सामान असेल तर काय 10 कधी मी 2 पोग येतो, मी 2 पोग आणि आज एक ब्राह्मण बघायचं आहे भेट ना का ते पण नाही वेळ. हे काम का बघत काम काय वेळ कधीच येत नाही. भयाचं काम आहे, भयाचं काम आहे. भया मला 2000 देतोय, भया 2000 देतोय. अनुदिन बघितलं ह्याच्यात पुढे काय ते मी पाहिलं नाही. अरे पहिल्यांदा ते ना सांगते ते न्यास करतो ना ती गोष्ट वेगळी. हो आप प्रोखनी अनुदिने अनुतापे तामगो धावरे धावाता सुजन जन थंड का थंड खूप थंड आहे. येऊ नका म्हणून सांगितलं रे आरोग्य विभागानं. हो ना ते काहीतरी उष्माघात आमच्या 10-12 कपडे झाले असतात. तुला कमीत कमी दिवसाच्या 2 जरी झाल्या तर म्हणजे 60 महिन्याच्या म्हणजे एकादशी आणि 4 दिवस वेगळे बाजूला काढले दिवसा 2 आणि एकादशीची 2 म्हणजे 6. दिवसा 2 करू काय होत नाही. मगतवते भवस मधुमत्तमः ऋतस्य योनिमादं स्वाहा। ॐ शिवनापुतिवानक्षाणवेशने यचामशमदपद स्वाहा। ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वदेवेभ्यो नमस्ते। ॐ अग्नाय वीतये गुणानो हविदातये निबोधादति भगेश स्वाहा। ॐ अग्निं दूतं गुणेमहे ओतागं विश्वेदसम् अधियज्ञदगतं स्वाहा। ॐ नमः शर्वाय च पशुपतये च स्वाहा। ॐ यमाय सोमो यमाय दूताहविः यमो ॐ असिवीरसभुगे पराधि अधिदभगदोयमानयते हनुमते भोगते वस स्वाहा। ॐ द्वैतङ्गयुवानमगण भीममात्मगां प्रायते गतवानो नन्दे स्मिनमुनतेना स्वाहा। ॐ असन्वन्तमयजमानमिच्छते स्थितस्यान्वेजि अन्यमस्मदिशातेत्यानमो देवी नगुते नमो तुभ्यं स्वाहा। ॐ आग्नेयवतमानो निवेदयन्नमगतमगतञ्च ॐ योगो अग्नौ योऽप्सयोषधिषुगुरुगुरुवानुगुणामे तस्मै गुरुगाय नमो स्वाहा। ॐ इमं मे वनषुदेवमद्याजमगळ्या त्वामवतयाजके स्वाहा। ॐ शन्नो देवी गभिष्टयापो भवन्तु पीतये नयो गभिष्टबन्धु न स्वाहा। ॐ नमो भवाय गुरुगाय स्वाहा। ॐ आनो नियुद्भिजनेभ्यद्भगं सदगनेभ्याय यज्ञं वायो अस्मिन् सवने मादय स्वयूयं पादविदान स्वाहा। ॐ वातावाद्भेषं तन्नो मयो मनो गदे। कनायो ॐ तमीजाननगतदपदिं यन्मवते ओमय वयां पूजामविदाविदमनपदे स्वाहा ॐ आप्याय दुमे देवदमगण्यां वावायसङ्गते स्वाहा ॐ वयं दोमगरे तव मनतनुर्भगवतः प्रजावन्तजयमय स्वाहा ॐ तत्पूजाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात् स्वाहा ॐ अभितवा देवतपितगेशानुवाग्याराव भागमीमहे स्वाहा ॐ आदिप्रत्नदेवादयं प्रगोदे देवा स्वाहा ॐ नमो उग्राय भीमाय च स्वाहा ॐ नमोऽयं नमागोतमस्मभ्यं दत्तावणमन्योः भीमदानागदयप्रकारादुपर्यन्तां स्वाहा ॐ सौनृतमभयं मागोतमस्मभ्यं दत्तावणमन्योः ॐ सौनृतमभयं मागोतमस्मभ्यं दत्तावणमन्योः भीमदानागदयप्रकारादुपर्यन्तां स्वाहा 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 ॐ अग्निरूपी ॐ अग्निरूपिः सविता सोमैः इन्द्रभुक्तामदैः मिताभुक्नावाशिषा अङ्गसुधिष्णुअग्निभिः मधुसुरविधानाभ्याम् अवपोक्षणेभिः उदयो भगिजा हृदयवेद्या सोमो दीक्षया तुष्टेऽग्नेन विष्णुयज्ञेन वसवाज्येन आदित्यादक्षिणाभिः विश्वेदेवाभूजा पूषाध्वगाकागेन बृहस्पतिप्रबोधया प्रजापतिगुद्गीतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अगश्रद्धया स्वाहा। आवप्रोहिणीभिः औषधयो बर्हिषा अतिर्वेद्या सोमोदीप्या विष्णुयज्ञेन राज्येन आदित्यादक्षिणाभिः विश्वे देवा ऊर्जा ऊर्जात्मका कारिणा बृहस्पतिपर्वतया यापतिर्गीतेन अन्तरिक्षपवित्रेण वायुपादैः। ॐ अग्निगजोभिः सविता त्वमैः यन्द्रोक्तामदैः मित्राहुनां वाशजा अङ्गसु धिष्णि अग्निभिः मगधसुधविधानाभ्याम् अपपोक्षणेभिः ओजयो मगिजा ऋतिगवेद्या सोमो दीक्षया तुष्टयज्ञेन विष्णुयज्ञेन वसवाद्येन आदित्यादक्षिणाभिः विश्वे देवावूजा पूषाद्वगाकागेन बृहस्पतिप्रचोदया प्रजापतिगुद्गीतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। अष्टेद्मेन विष्णुर्यज्ञेन वसवाज्येन आदित्यादक्षिणाभिः विश्वेदेवा ऊर्जा पूषा स्वगाकारेण बृहस्पतिः परोदया प्रजापतिर्गीधेन अन्तरिक्षमविद्रेण वायुः अहग्श्रद्धया स्वाहा। ॐ अग्निगजोभिः सविता त्वमैः इन्द्रभुक्तामदैः मित्रावग्ना वायुजा अङ्गदुष्णि अग्निभिः मरुसुरविधानाभ्याम् अपूर्णेभिः उदयो भगिजा दिगवेद्या सोमो दीक्षया तुष्टयज्ञेन विष्णुयज्ञेन वसवाद्येन आदित्यादक्षिणाभिः विश्वेदेवा ऊर्जा पूषा स्वगाकारेण बृहस्पतिप्रचोदया प्रजापतिगुतेन अन्तरिक्षमविद्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। आदित्याक्षिणाभिः ऊर्जा पूजात्मका कारिणा बृहस्पतिः परोदया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुः अहग्श्रद्धया स्वाहा। ॐ अग्निगजोभिः सविता त्वमैः इन्द्रभुक्तामदैः मित्रावरुणा वायुजा अङ्गदुष्णिभिः मगधसुरविधानाभ्याम् अपूर्णेभिः ओजयो भगिजादिगवेद्या सोमोदीक्षया तुष्टयज्ञेन विष्णुयज्ञेन वसवाद्येन आदित्यादक्षिणाभिः विश्वे ऊर्जा पूषा स्वगाकारेण बृहस्पतिप्रचोदया प्रजापतिर्गीतेन अन्तरिक्षमविद्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। मित्रावरुणा वायुजाङ्गिरतुष्णैरग्निभिः मृतसुधाविधानाभ्याम् आपप्रोग्निभिः ओषधयो परिजादिर्वेद्या सुमोदीर्या दुष्टेद्मेन विष्णुर्यज्ञेन वध्वाजेन आदित्यादक्षिणाभिः विश्वे देवा ऊर्जा पूषा स्वगाकारिणा बृहस्पतिपरोधया प्रजापतिर्गीतेन अन्तरिक्षमविद्रेण वायुः अहग्श्रद्धया स्वाहा। ॐ अग्निगजोभिः सविता त्वमैः इन्द्रभुक्तामदैः मित्रावरुणा वायुजा अङ्गसु धिष्णि अग्निभिः मगधसुधविधानाभ्याम् अपपूर्णेभिः ओजयो भगिजा अदितिगवेद्या सोमो दीक्षया तुष्टयज्ञेन विष्णुयज्ञेन वसवाज्येन आदित्यादक्षिणाभिः विश्वे देवा ऊर्जा पूषा स्वगाकारेण बृहस्पतिप्रचोदया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। फोन करायचे येतात ते जगन्नाथ ना ते पोर येणार आहे मग जाऊ लक्ष ठेव पोरावर, कुठं जाऊ दे नको. हा येणार आहे, हां त्यांना काय करायचं मोनीची मामी बोलतात. म्हणजे ओंकार केला पाहिजे. काय नाही ते मला मी म्हणलं ओम, ते म्हणे. नाही का गावरान? नाही मिळत. कलम पाहिजे की झाड पाहिजे? काय पाहिजे? नाही नाही, मला आंबा पाहिजे खायला. आंबा इकडे कुठे? आंबा कोकणातला. कोकणातच का? होईल तयार, पण मे एंडिंगला तयार होईल. आपल्या इकडचा गावठी पाहिजे. विचार खिडकी घे जायचं. किती वाजता गेले? धन्यवाद. ॲक्टिव्ह मूडमध्ये किती वाजता? इदं विचक्रमे त्रेधानि ते पदं समूढमस्य बांसुरे पाण्डुकाका मला नंदूचा फोन आला. नंदू हो अरे अरे जात नाही कुंडलीतून देव. करे सुरू गुरुजी. इदं विचक्रमे त्रेधानि ते पदं समूढमस्य बांसुरे ॐ इन्द्रायेन्दो मगतवाते पसमधुमतमः गतस्य निमादं स्वाहा. ॐ एक श्रद्धांदेवा नाही बसले अजून. करायचं सुरू. इंद्रायेन्दो मरुदवदे पसमधुमतमः गतस्य निमादं स्वाहा. ॐ स्योनापरिवानव्याणवेगने यच्छान क्षमदपद स्वाहा. ॐ अगोगेभ्यो दगोगेभ्यो गोगोगदगेभ्यः सर्वेभ्यो नमस्ते स्वाहा. ॐ अग्नायाय विदये गुणानो विदाते स्वाहा. ॐ अग्निं दूतं गुणिमयोतागं विश्वेदम् अद्यन्यगुणं स्वाहा. ॐ नमः शर्वाय पशुपतये च स्वाहा. ॐ यमाय सोमो यमाय दूताभिः यमो यज्ञो गणनतनुनो तदङ्कर स्वाहा. ॐ असि विगसो अन्योऽसि भुगिप्रादिः अजितमानाय स्वाहा. ॐ द्वैजताङ्गतयुवानमगणमिमुमात्मगाम् ॐ असन्मन्तमैरमानस्य मिषते तस्य रसस्यान्वेधि अन्यमस्मद्वारिनमो दिविनुतेभ्यो नमस्ते विमत्स्य स्वाहा. ॐ आकर्णयतावतमानुवेद्यनमगमगतञ्च हिरण्येन विदार्धेन देवो याति भुवनानि पश्यन् स्वाहा. ॐ यो हृदयो अग्नौ यो अप्सुयोषुजगदुषाभूणावेतस्मै हृदयाय नमो स्वाहा. ॐ इमं मे वनुषुधि हव मध्याजमगुल्या वस्याजके स्वाहा. ॐ शन्नो देवी अभिष्टयापो भवन्तु संयोगभिषवन्तु न स्वाहा. ॐ नमो भवाय च हृदयाय च स्वाहा. ॐ आनो नियद्भिषदने वेद्वयं सहद्गणे विगुपयाहि यज्ञं वायो अस्मिन् सवने मालयस्वयूयं पाठसद्विदान स्वाहा. ॐ वातावार्भेजं नो मयो भयो नो गदे गणायोदाय स्वाहा. ॐ समीशानन्दगतसत्परिं यन्मोदे भूमये वयां पूजामयताविरदमये स्वाहा. ॐ आप्याय सुमेते विश्वसोमगण्यं भवावसङ्गते स्वाहा. ॐ वयं सोमगते तव मनतनुविगतः प्रजापन्तदेमये स्वाहा. ॐ तत्पूजा विद्महे महादेवाय धीमहि तन्नो प्रचोदयात् स्वाहा. ॐ अभितवा देवसवितयेशानं वाग्यानां तावन्भागमीमहे स्वाहा. ॐ आदिप्रत्नगतरोरुतिपजनिवादयं प्रयुते दिवा स्वाहा. ॐ नमो उग्राय भीमाय च स्वाहा. ॐ संसृटं समाकृतम् अस्मभ्यं दत्तां वृणश्य मन्युः भियं दधाना हृदयेषु यत्र वपराजिता सोपनिलयन्तां स्वाहा. संसृटं समाकृतमस्मभ्यं दत्तां वृणश्य भियं दधाना हृदयेषु यत्र वपराजिता सोपनिलयन्तां स्वाहा. ॐ संसृटं धनमभयं समाकृतम् अस्मभ्यं दत्तां वृणश्य मन्युः भियं दधाना हृदयेषु यत्र वपराजिता सोपनिलयन्तां स्वाहा. संसृटं समाकृतमस्मभ्यं दत्तां वृणश्य मन्युः भियं ॐ धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधाना हृदयेषु यत्र वपराजिता सोपनिलयन्तां स्वाहा. ॐ संसृटमभयं समाक्रोधमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधाना हृदयेषु यत्र वपराजिता सोपनिलयन्तां स्वाहा. ॐ संसृटं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधाना हृदयेषु यत्र वपराजिता सोपनिलयन्तां स्वाहा. ॐ संसृटमभयं समाक्रोधमस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधाना हृदयेषु यत्र वपराजिता सोपनिलयन्तां स्वाहा. ॐ संसृटं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णस्य मन्युः भियं दधाना हृदयेषु शत्रवपराजितासो अपनिलयन्तां स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णश्च मन्युः भियं दधाना हृदयेषु शत्रवपराजितासो अपनिलयन्तां स्वाहा। संदृष्टमभयं समाक्रोधमस्मभ्यं दत्तां वर्णश्च भियं दधाना हृदयेषु शत्रवपराजितासो स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णश्च मन्युः भियं दधाना हृदयेषु शत्रवपराजितासो अपनिलयन्तां स्वाहा। संदृष्टं धनमभयं समाक्रोधमस्मभ्यं दत्तां वर्णश्च भियं दधाना हृदयेषु शत्रवपराजितासो स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णश्च मन्युः भियं दधाना हृदयेषु शत्रवपराजितासो अपनिलयन्तां स्वाहा। संदृष्टं धनमभयं समाक्रोधमस्मभ्यं दत्तां वर्णश्च भियं दधाना हृदयेषु शत्रवपराजितासो स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णश्च मन्युः भियं दधाना हृदयेषु शत्रवपराजितासो अपनिलयन्तां स्वाहा। संदृष्टं धनमभयं समाक्रोधमस्मभ्यं दत्तां वर्णश्च भियं दधाना हृदयेषु शत्रवपराजितासो स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णश्च मन्युः भियं दधाना हृदयेषु शत्रवपराजितासो अपनिलयन्तां स्वाहा। संदृष्टं धनमभयं समाक्रोधमस्मभ्यं दत्तां वर्णश्च भियं दधाना हृदयेषु शत्रवपराजितासो स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णश्च मन्युः भियं दधाना हृदयेषु शत्रवपराजितासो अपनिलयन्तां स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधमस्मभ्यं दत्तां वर्णश्च भियं दधाना हृदयेषु शत्रवपराजितासो स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णश्च मन्युः भियं दधाना हृदयेषु शत्रवपराजितासो अपनिलयन्तां स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधमस्मभ्यं दत्तां वर्णश्च भियं दधाना हृदयेषु शत्रवपराजितासो स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णश्च मन्युः भियं दधाना हृदयेषु शत्रवपराजितासो अपनिलयन्तां स्वाहा। संदृष्टं धनमभयं समाक्रोधमस्मभ्यं दत्तां वर्णश्च भियं दधाना हृदयेषु शत्रवपराजितासो स्वाहा। ॐ संदृष्टं धनमभयं समाक्रोधम् अस्मभ्यं दत्तां वर्णश्च मन्युः भियं दधाना हृदयेषु शत्रवपराजितासो अपनिलयन्तां स्वाहा। सविता त्वमेः इन्द्रौक्तामदैः मित्राहुनां वाशिषा अङ्गदृष्णिअग्निभिः मकुटसदृशविधानाभ्याम् अवपुग्नेभिः उदयो भगिजा अदिगवेद्या सोमो दीक्षया तुष्टेग्मेण विष्णुयत्नेन वसवाज्येन अर्चनाभिर्देवाभूजापुरद्वकागेन भगवतिप्रबोधया प्रियावद्गुरेण निर्मवित्रेण वायुपात्रैः अगश्रद्धया स्वाहा। ॐ अग्निगडुभिः सविता सोमैः इन्द्रौक्तामदैः मित्राहुनां वाशिषा अङ्गदृष्णिअग्निभिः मकुटसदृशविधानाभ्याम् अवपुग्नेभिः उदयो भगिजा अदिगवेद्या सोमो दीक्षया तुष्टेग्मेण विष्णुयत्नेन वसवाज्येन अर्चनाभिर्वे देवाभूजा पूषा स्वगाकागेन भगवतिप्रबोधया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। यजभिः सविता स्तोमैः इन्द्रोक्तामदैः मित्रावरुणा वायुजा अग्निरसो यज्ञा आङ्गिरसो दिष्णैरग्निभिः मरुतसदभिर्धानाभ्याम् आपः ओषधयो परिहिता नदिर्वेद्या सोमो दीक्षया दुष्टेध्मेन वेण्णर्यत्नेन वसव आज्येन आदित्या दक्षिणाभिः विशुद्ध्या ऊर्जा सदा पूषा स्वगाकारिण बृहस्पतिः पर्वतया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुः पात्रैः अहगश्रद्धया स्वाहा। ॐ अग्निगजोभिः सविता त्वमैः इन्द्रौक्तामदैः मित्रावुग्नां वशिषा अङ्गदृष्णि अग्निभिः मकुटसदविधानाभ्याम् अपोग्नेभिः उदयो भगिजा अदिगवेद्या सोमो दीक्षया तुष्टेग्मेण विष्णुयत्नेन वसवाज्येन दक्षिणाभिः विश्वे देवावूजा पुरासुगाकागेन भगवतिप्रबोधया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। सविता सोमैः इन्द्रौक्तामदैः मित्रावरुणा वायुजा अङ्गिरसुष्णैरग्निभिः वरदसुतहविर्धानाभ्याम् आपप्रोग्निभिः ओषधयो परिजादिर्वेद्या सोमो दीक्षया दुष्टेध्मेन विष्णुर्यत्नेन वसवाज्येन आदित्यादक्षिणाभिः विश्वदेवा ऊर्जा पूजा स्वगाकारिणा बृहस्पतिः पर्वतया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुः पात्रैः अहगश्रद्धया स्वाहा। ॐ अग्निगजोभिः सविता त्वमैः इन्द्रौक्तामदैः मित्रावरुणा वाशिषा अङ्गिरसुधिष्णियैरग्निभिः मकुटसदृशविधानाभ्याम् अपपूर्णेभिः विश्वेदेवयो भगिजा अदिगवेद्या सोमो दीक्षया तुष्टेग्मेण विष्णुयत्नेन वसवाज्येन अर्चनाभिः विश्वे देवावूजा पुरासुगाकागेन भगवतिप्रबोधया प्रजापतिर्गीतेन अन्तरिक्षं पवित्रेण वायुपात्रैः अहगश्रद्धया स्वाहा। यजुभिः सविता सोमैः इन्द्रौक्तामदैः मित्रावरुणा वायुजा अङ्गिरसो दिष्णैरग्निभिः मृतसुतोभिर्धानाभ्याम् आपप्रोग्निभिः ओषधयो परिजा अजद्रिपेद्या सोमो दीक्षा दुष्टेध्मेन विष्णुर्यत्नेन वसवाज्येन आदित्यादक्षिणाभिः विश्वदेवा ऊर्जा पूजा स्वगाकारिणा। बृहस्पतिः परोदया प्रजापतिर्गीतेन अन्तरिक्षमविद्रेण वा युष्पाद्रैः अहगुश्रद्धया स्वाहा। ॐ अग्निरुभेदविदादमेन गौडामदेमिन्द्रावनावजया आपपूर्णेभियोजभगिजादिवेद्यादमोदीक्षयाद्वटेग्मेणा विष्णुयत्नेनावसवाज्येन आदित्यादक्षिणाभिर्वेदेवाभूजापुराकागेनाभगवतिप्रगोदया वयोपाद्गैः अगश्रद्धया स्वाहा। अग्निर्यजुभिः सविदास्तोमैः इन्द्रोक्तामदैः इन्द्रावरुणा वायुजा आङ्गिरसो दक्षिणैरग्निभिः मरुतसुधाभिर्धानाभ्याम् आपप्रोगिणीभिः ओषधयो परिजादिर्वेद्या सोमोदीर्या त्वष्टेध्मेन विष्णुर्यज्ञेन वसवाज्येन आदित्यादिनाभिः विश्वदेवा ऊर्जा पूजात्मकाकारिणा बृहस्पतिः परोधया प्रजापतिर्गेदेन अन्तरिक्षमपित्रेण वायुः अहगिश्रद्धया स्वाहा। ॐ अग्निर्भिः सविता स्तोमैः इन्द्रउक्तामदैः मित्रावरुणा अङ्गिरसो धिष्ण्यै अग्निभिः मगधसदोहविधानाभ्याम् आपप्रोक्षणेभिः ओषधयो बलिजा अदितिवेद्या सोमो दीक्षया त्वष्टेग्मेन विष्णुयज्ञेन वसवाज्येन आदित्या दक्षिणाभिः विश्वे देवा ऊर्जा पूजा स्वकालेन बृहस्पतिः प्रोदया प्रजापतिरुद्गीतेन अन्तरिक्षं पवित्रेण वायुपाद्रैः अहगश्रद्धया स्वाहा। चला या पुन्हा कलश घ्या या देवाकडे। आतमध्ये चला बसून घ्या यजमान। गावा ठिकाणी हवन पहिलं त्र्यंबक आहे ते हे काढून देतो परत क्षेत्रपाल भैरव योगिनी ते घ्यायला लागेल आपल्याला नाही झालं तर। ओम आता हवन आहे त्यांना काय हवनात द्रव्य द्रव्य कमी असेल तर ते पटकन थोडं थोडं टाकून दे। तिकडे लाया होता बा लाया। चला यजमान बसा, उशीर करू नका, वेळ कमी आहे। हा? ते जाम असतात। ओम इदं विष्णुर्वचक्रमेन्द्रधानदते पदं समूढमस्य भावसुरे। ओम चला बसले सर्व। ओम त्र्यंबकं सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ते प्रसादचं बोलू दे, बाकी काय नाही। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्। पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। इकडेच राहील दूर, बाहेर जाणार नाही। वर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मुक्षीयमामृता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय धा स्वाहा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय धा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय धा स्वाहा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय धा स्वाहा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय स्वाहा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय धा स्वाहा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय धा स्वाहा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय धा स्वाहा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय धा स्वाहा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय धा स्वाहा। ॐ केतुं गृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्रजाय धा स्वाहा। ॐ केतुं गृण्वन्न गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। केतुं गुणवन्न केतवे पेशो मर्या थोडी टाक थोडी समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। बस बस। केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद् स्वाहा। ओम केतुं गुणवन्न केतवे पेशो मर्या अपेशसे समुषिद्विरजायथा स्वाहा। चला सगळे यजमान नमस्कार करा, उठा आता। आदेश ब्रह्मादी मंडल योगिनी क्षेत्रपाल भैरव सगळ्यांचा एक एक फक्त तुपाचा होती। नाही नाही भात कशाला लागणार आता। ते स्वाहा। ॐ सोमाय नमः स्वाहा। ॐ ईशानाय नमः स्वाहा। ॐ इन्द्राय नमः स्वाहा। ॐ अग्नये नमः स्वाहा। ॐ यमाय नमः स्वाहा। ॐ निरतये नमः स्वाहा। ॐ वरुणाय नमः स्वाहा। ॐ वायवे नमः स्वाहा। ॐ अष्टवसुभ्यो नमः स्वाहा। ॐ एकादशद्रेभ्यो नमः स्वाहा। ॐ द्वादशादित्येभ्यो नमः स्वाहा। ॐ अश्विभ्यां नमः स्वाहा। ॐ विश्वेभ्यो देवेभ्यो नमः स्वाहा। ॐ सप्तयक्षेभ्यो नमः स्वाहा। ॐ सर्वेभ्यो नमः स्वाहा। ॐ गन्धर्वाप्सरोभ्यो नमः सरेभ्यो नमः स्वाहा। ॐ स्कन्दाय नमः स्वाहा। ॐ नन्दीश्वराय नमः स्वाहा। ॐ शूलाय नमः स्वाहा। ॐ महाकालाय नमः स्वाहा। ॐ दक्षाय नमः स्वाहा। ॐ दुर्गायै नमः स्वाहा। ॐ विष्णवे नमः स्वाहा। ॐ स्वदायै नमः स्वाहा। ॐ मृत्युरोगेभ्यो नमः स्वाहा। ॐ गणपतये नमः स्वाहा। ॐ आदिभ्यो नमः स्वाहा। मरुद्भ्यो नमः स्वाहा। भूम्यै नमः स्वाहा। गङ्गानदीभ्यो नमः स्वाहा। सप्तसागरेभ्यो नमः स्वाहा। ॐ मेरवे नमः स्वाहा। ॐ गदायै नमः स्वाहा। ॐ त्रिशूलाय नमः स्वाहा। ॐ वज्राय नमः स्वाहा। ॐ शक्तये नमः स्वाहा। ॐ दण्डाय नमः स्वाहा। ॐ खड्गाय नमः स्वाहा। ॐ पाशाय नमः स्वाहा। ॐ अङ्कुशाय नमः स्वाहा। ॐ गौतमाय नमः स्वाहा। अङ्कुशाय नमः। ॐ भरद्वाजाय नमः स्वाहा। ॐ विश्वामित्राय नमः स्वाहा। ॐ कश्यपाय नमः स्वाहा। ॐ जमदग्नये नमः स्वाहा। ॐ ऐन्द्रे नमः स्वाहा। ॐ वशिष्ठाय नमः स्वाहा। ॐ अद्रये नमः स्वाहा। ॐ अरुन्धत्यै नमः स्वाहा। ॐ ऐन्द्रै नमः स्वाहा। ॐ कौमार्यै नमः स्वाहा। ॐ ब्राह्म्यै नमः स्वाहा। ॐ वाराहिष्यै नमः स्वाहा। ॐ चामुण्डायै नमः स्वाहा। ॐ वैणव्यै नमः स्वाहा। ॐ माहेश्वर्यै नमः स्वाहा। ॐ वैनायक्यै नमः स्वाहा। ॐ असिताङ्गभैरवाय नमः स्वाहा। ॐ नृभैरवाय नमः स्वाहा। ॐ चण्डभैरवाय नमः स्वाहा। ॐ क्रोधभैरवाय नमः स्वाहा। ॐ उन्मत्तभैरवाय नमः स्वाहा। ॐ कपालभैरवाय नमः स्वाहा। ॐ भीषणभैरवाय नमः स्वाहा। ॐ संहारभैरवाय नमः स्वाहा। सुरु ओम अजराय नमः स्वाहा। ओम अजराय नमः स्वाहा। ओम व्यापकाय नमः स्वाहा। ओम चंद्रचौराय नमः इंद्रचौराय नमः स्वाहा। ओम इंद्रमूर्तये नमः स्वाहा। ओम उक्षाय नमः स्वाहा। ओम कूष्मांडाय नमः स्वाहा। ओम वारुणाय नमः स्वाहा। ओम बटुकाय नमः स्वाहा। ओम विमुक्ताय नमः स्वाहा। ओम लिप्तकाय नमः स्वाहा। ओम लीलाकाय नमः स्वाहा। ओम हृतवे नमः लीलाकाय नमः। ओम एकदंष्ट्राय नमः स्वाहा। ओम ऐरावदाय नमः स्वाहा। ओम औषधिघ्नाय नमः स्वाहा। ओम बंधनाय नमः स्वाहा। ओम दिव्यंकाय नमः स्वाहा। ओम कंबलाय नमः स्वाहा। ओम भीषणाय नमः स्वाहा। ओम गवयाय नमः स्वाहा। ओम घंटाय नमः स्वाहा। ओम व्यालाय नमः स्वाहा। ओम अनवे नमः स्वाहा। ओम चंद्रवारुणाय नमः स्वाहा। ओम पटाटोकाय नमः स्वाहा। ओम जटाललाय नमः स्वाहा। ओम ऋत्वे नमः स्वाहा। ओम घंटेश्वराय नमः स्वाहा। ओम विटंकाय नमः स्वाहा। ओम मणिमानाय नमः स्वाहा। ओम गणबंधवे नमः स्वाहा। ओम डामराय नमः स्वाहा। ओम ढुंडुकर्णाय नमः स्वाहा। ओम स्थवीराय नमः स्वाहा। ओम दंतुराय नमः स्वाहा। ओम धनदाय नमः स्वाहा। ओम नागकर्णाय नमः स्वाहा। ओम महाबलाय नमः स्वाहा। ओम भेक्ताराय नमः स्वाहा। ओम चीकराय नमः स्वाहा। ओम सिंहाय नमः स्वाहा। ओम मृगाय नमः स्वाहा। ओम यक्षाय नमः स्वाहा। ओम मेघवाहनाय नमः स्वाहा। ओम तीक्ष्णोष्ठाय नमः स्वाहा। ओम अनलाय नमः स्वाहा। ओम शुल्कतुंडाय नमः स्वाहा। ओम सुधालापाय नमः स्वाहा। ओम बर्बरकाय नमः स्वाहा। ओम पवनाय नमः स्वाहा। ओम पावनाय नमः स्वाहा। ओम पावनाय नमः स्वाहा। गुरुजी करू सुरू ब्रेक परत। योगिनी मंडल देवता ओम श्री ऐं महाकाल्यै नमः स्वाहा ह्रीं महालक्ष्मी नमः स्वाहा क्लीं महासरस्वत्यै नमः स्वाहा ॐ विश्वदुर्गायै नमः स्वाहा ॐ विद्योदिन्यै नमः स्वाहा ॐ मालाधर्यै नमः स्वाहा ॐ महामायायै नमः स्वाहा ॐ मायावत्यै नमः स्वाहा ॐ शुभायै नमः स्वाहा ॐ यशस्विन्यै नमः स्वाहा ॐ त्रिनेत्रायै नमः स्वाहा ॐ ललजुभायै नमः स्वाहा ॐ शङ्खिन्यै नमः स्वाहा ॐ यमघण्टायै नमः स्वाहा ॐ कालिकायै नमः स्वाहा ॐ चर्चिकायै नमः स्वाहा ॐ यक्षिण्यै नमः स्वाहा ॐ सरस्वत्यै नमः स्वाहा ॐ चण्डिकायै नमः स्वाहा ॐ चित्रघण्टायै नमः स्वाहा ॐ सुगन्धायै नमः स्वाहा ॐ कामाक्षै नमः स्वाहा ॐ भद्रकाल्यै नमः स्वाहा ॐ वरायै नमः स्वाहा ॐ कान्ताक्षै नमः स्वाहा ॐ कोटराक्षै नमः स्वाहा ॐ नीलाङ्कायै नमः स्वाहा ॐ सर्वमङ्गलायै नमः स्वाहा ॐ ललितायै नमः स्वाहा ॐ त्वरितायै नमः स्वाहा ॐ भुवनेश्वर्यै नमः स्वाहा ॐ घण्टपान्यै नमः स्वाहा ॐ शूलिन्यै नमः स्वाहा ॐ दण्डिकायै नमः स्वाहा ॐ अम्बिकायै नमः स्वाहा ॐ शूलेश्वर्यै नमः स्वाहा ॐ बाणवत्यै नमः स्वाहा ॐ धनुधरायै नमः स्वाहा मोहोल्लासायै नमः स्वाहा विशालाक्षै नमः स्वाहा त्रिपुरायै नमः स्वाहा भगमालिन्यै नमः स्वाहा दीर्घकेश्यै नमः स्वाहा घोरनायै नमः स्वाहा वारायिषै नमः स्वाहा महोदर्यै नमः स्वाहा कामेश्वर्यै नमः स्वाहा गुह्येश्वर्यै नमः स्वाहा भूतनाथायै नमः स्वाहा महारावयायै नमः स्वाहा महारवायै नमः स्वाहा ज्योतिष्मत्यै नमः स्वाहा कृत्तिवासायै नमः स्वाहा मृण्डिन्यै नमः स्वाहा शववाहिन्यै नमः स्वाहा शिवाङ्कर्यै नमः स्वाहा लिङ्गहस्तायै नमः स्वाहा भगवक्त्रायै नमः स्वाहा गगनाय नमः स्वाहा मेघवाहनाय नमः स्वाहा मेघघोषायै नमः स्वाहा नारसिंह्यै नमः स्वाहा कालिघ्न्यै नमः स्वाहा श्रीधर्यै नमः स्वाहा तेजस्यै नमः स्वाहा क्षामायै नमः स्वाहा मातङ्ग्यै नमः स्वाहा नरवाहनायै नमः स्वाहा इन्द्राण्यै नमः स्वाहा दुर्गायै नमः स्वाहा जयायै नमः स्वाहा विजयायै नमः स्वाहा अजितायै नमः स्वाहा विश्वमङ्गलायै नमः स्वाहा भद्ररूपिण्यै नमः स्वाहा भुवनेश्वर्यै नमः स्वाहा राजराजेश्वर्यै नमः स्वाहा भूर्भुवः स्वाहा स्वाहा। अदा यदस्येति सृष्टकृतं का भैरव झालं ना? नाही भैरव राहिले, भैरव झाले ना याच्यात मला भैरव योगी क्षेत्रपाल होते का भैरव? हां क्षेत्रपाल होते, क्षेत्रपाल। गुरुजींना बोलवा, गुरुजींना। ए विजय, विजय पानसे, विजय पानसे। ॐ श्रीमद्भैरवाय नमः स्वाहा ॐ शम्भुभैरवाय नमः स्वाहा नीलकण्ठभैरवाय नमः स्वाहा विशालभैरवाय नमः स्वाहा मार्तण्डभैरवाय नमः स्वाहा मनुप्रभैरवाय नमः स्वाहा स्वच्छन्दभैरवाय नमः स्वाहा असिदाङ्गभैरवाय नमः स्वाहा खेचरभैरवाय नमः स्वाहा संहारभैरवाय नमः स्वाहा विरूपभैरवाय नमः स्वाहा विरूपाक्षभैरवाय नमः स्वाहा नानारूपधरभैरवाय नमः स्वाहा वराहभैरवाय नमः स्वाहा रुरुभैरवाय नमः स्वाहा कुन्दभैरवाय नमः स्वाहा गात्रभैरवाय नमः स्वाहा उन्मत्तभैरवाय नमः स्वाहा मेघनाथभैरवाय नमः स्वाहा मनोवेगभैरवाय नमः स्वाहा क्षेत्रपालभैरवाय नमः स्वाहा कोपापहर विपापहर भैरवाय नमः स्वाहा निर्भय भैरवाय नमः स्वाहा विजित भैरवाय नमः स्वाहा प्रेत भैरवाय नमः स्वाहा लोकपाल भैरवाय नमः स्वाहा गदाधर भैरवाय नमः स्वाहा वज्रहस्त भैरवाय नमः स्वाहा महाकाल भैरवाय नमः स्वाहा प्रचंड भैरवाय नमः स्वाहा अजेय भैरवाय नमः स्वाहा अनंत भैरवाय नमः स्वाहा भ्रामक भैरवाय नमः स्वाहा संहार भैरवाय नमः स्वाहा कुलपालक भैरवाय नमः स्वाहा चंडबाल भैरवाय नमः स्वाहा प्रजापाल भैरवाय नमः स्वाहा रक्तांग भैरवाय नमः स्वाहा वेगाविवीक्ष वीक्षण भैरवाय नमः स्वाहा अरुण भैरवाय नमः स्वाहा धरापाल भैरवाय नमः स्वाहा कुंडलनेत्र भैरवाय नमः स्वाहा मंत्रनाथ भैरवाय नमः रुद्रपितामह भैरवाय नमः स्वाहा विष्णु भैरवाय नमः स्वाहा बटुकनाथ भैरवाय नमः स्वाहा भूतनाथ भैरवाय नमः स्वाहा वेदाल भैरवाय नमः स्वाहा त्रिनेत्र भैरवाय नमः स्वाहा त्रिपुरांतक भैरवाय नमः स्वाहा वरद भैरवाय नमः स्वाहा। प्रवर्तकवास भैरवाय नमः स्वाहा शशि सकल भूषण भैरवाय नमः स्वाहा सर्वभूत हृदय भैरवाय नमः स्वाहा घोरसायक भैरवाय नमः स्वाहा भयंकर भैरवाय नमः स्वाहा भुक्ति मुक्ति प्रद भैरवाय नमः स्वाहा कालाग्नि भैरवाय नमः स्वाहा महारुद्र भैरवाय नमः स्वाहा भयानक भैरवाय नमः स्वाहा दक्षिण मुख भैरवाय नमः स्वाहा भीषण भैरवाय नमः स्वाहा क्रोध भैरवाय नमः स्वाहा सुखा संपत्तिदायक भैरवाय नमः स्वाहा। गुरुजी काल रुद्र घेतलंय का ते पलीकडचं रुद्राचं घेतलंय काल? हा समोरचा रुद्र घेतलंय आणि त्याचं ते येतो त्या ऋषभम्माचं केलं ना आपण नाही केलं ना चतुर्वार घ्या। ओम ऋषभम्माजमानानां सपत्नानां विशासहि हन्तारं शत्रूणां कृतिविराजं गोपतिङ्गवां स्वाहा। ओम ऋषभम्माजमानानां सपत्नानां विशासहि हन्तारं शत्रूणां कृतिविराजं गोपतिङ्गवां स्वाहा। ओम ऋषभम्माजमानानां सपत्नानां विशासहि हन्तारं शत्रूणां कृतिविराजं गोपतिङ्गवां स्वाहा। ओम ऋषभम्माजमानानां सपत्नानां विशासहि हन्तारं शत्रूणां कृतिविराजं गोपतिङ्गवां स्वाहा। यदस्येति गुरुजी ओम यदस्य कर्मणोतिरेजं यद्वान्यूनम्यहाकारम् अग्निशस्सुकृतवाहं सर्वं दुष्टं सहतं करोतु मे अग्नये दुष्टकृते चौदते सर्वभ्राय चित्ताहुतीनां कामानां ते सर्वां कामान् स्वाहा। दुष्टकृतग्ने तन्नमः यन्हानेन रुद्रां रुद्राय पतये त्याच्यावर थांबलो तिथे एकदम पाहिजे रे तुला सोबत मदतीला। ओम रुद्राय पशुपतये स्वाहा। पशुपतये रुद्राय इदं नमः अयाश्चेति वामदोय अग्निपंक्तिः प्रायश्चित्ताज होमे विनियोगः। ओम अयाशाग्निसमितिर्मयासि अयोधाविदागुरुर्हव्यमोषानुभिषणं स्वाहा। अयाशग्निदं नमः अतो देवा मेधातिर्देवता गायत्री प्रायश्चित्ताज होमे विनियोगः। ओम अतो देवा वन्दनयतो विष्णुविजगमे पृथिव्यासुधामभिः स्वाहा। देवेभिर्नमः मेधातिर्विष्णुर्गायत्री प्रायश्चित्ताज होमे विनियोगः। ओम इदं विष्णुविजगमे त्रिधानदेपदं समूलमस्य पांसुके स्वाहा। विष्णुविदं नमः समस्तव्यार्धीनां विश्वामित्र भरद्वाज जमदग्नि भरद्वाज प्रजापतिरजयः अग्निवायु सूर्य प्रजापतयो देवता गायत्री उष्णि छन्दा अनुटुप छन्दा बृहद् छन्दांसि प्रायश्चित्ताज होमे विनियोगः। ओम भू स्वाहा अग्निदं नमः। ओम भू स्वाहा वायुविदं नमः। ओम स्वस्वाहा सूर्यदं नमः। ओम भूव स्वाहा प्रजापतिदं नमः। ज्ञातीति मन्त्रस्य हिरण्यगर्भोऽग्नितृष्टुभ ज्ञाता ज्ञातदोषमिदार्थं प्रायश्चित्ताज होमे विनियोगः। ओम अनाज्ञातं यज्ञस्य कृते मृतो अग्निदस्य कल्पयत् भगहित वेद यथा तदग् स्वाहा। अग्निदं नमः। ओम पुरुषो संमितो यज्ञो यज्ञ पुरुषो संमितः अग्निदस्य कल्पयत् भगहित वेद यथा तदग् स्वाहा। अग्निदं नमः यत्पागत्रेत्यान् दृष्टुभ प्रायश्चित्ताज होमे विनियोगः। ओम यत्पागत्रामनसादीन दक्षानो यज्ञस्य मनवते मरुतासः अग्निददाकृतविद्विजानन्यजिष्णो देवागर्तोषो यजाति स्वाहा। यद्वो देवा अभितपा मरुतस्तृष्टुभ मन्त्रतन्त्र विपर्यासाग्नि निमित्तकं प्रायश्चित्ताज होमे विनियोगः। ओम यद्वो देवा अतिपातयानै वाचा च प्रयुति देवहेडन रायो अस्माभिदुक्षणा यतेऽन्यत्रास्मन्मरुतस्तनुदेतनः स्वाहा। यज्ञोपघातो प्रायश्चित्तानि अस्मिन् कर्मिणि कृमि कीटक पिपीलिका भक्षकादि उपघात दोष परिहरार्थं द्वे मिन्दाहुतिं होष्यामि। ओम यन्मा आत्मानो मिन्दावोदग्निः पुनरार्हान् जातवेदा विदर्शिणी स्वाहा। मिन्दवते अग्नय इदं नमः। पुनरमेष्मिना। चक्षुराजदमक्षो स्वाहा मिन्दवत्यग्नेदन्न मम अस्मिन् कर्मणि स्वराक्षर पर्णभेषजित प्रत्यवाय परिहारार्थम् आविर्गिर्वित्याहमाचाउदिं ॐ आविर्गिर्वितो नो नमाप्याय हरिवो वर्धमानः जुलास्तोत्रोभ्यो मही गोत्रारुदासी भुजष्टो भाजो रते स्यां स्वाहा। सर्वकर्म सांगदादिद्रदं प्रायश्चित्तं करिष्ये। आधी संकल्प वेगळा करूयात आपण, संकल्प वेगळा करू त्याचा। मंत्र तंत्र स्वर न्यूनातिरिक्त लोपदोष परिहारार्थं प्रायश्चित्तं करिष्ये। अष्टोत्तर शतवारं मंत्र तंत्र स्वर न्यून अतिरिक्त लोप दोष सगळंच घेतलं ना आपण, सगळंच घेतलं। मंत्र तंत्र स्वर ओम स्वाहा ओम ओम भूर्भुवः स्वाहा ओम भूर्भुवः स्वाहा ओम भूर्भुवः स्वाहा ओम भूर्भुवः स्वाहा ओम भूर्भुवः स्वाहा। कुंद बस हां तुम्हीच घ्या गुरुजी। म्हणजे यतीपूजन करू, यतीपूजन करून त्याच्यात कळस देतो, ध्वज देतो, तीन फेरे मंदिराला मारतो। पण हे जागेवर बसून घ्या ना, हे मूर्ती जागेवर फिट करून घ्या सांगतो, बसून घेऊ पुन्हा वेळ होतो। अरे मूर्ती फिट केली ना मग ते वाळल्यानंतर आपला अभिषेक करता येईल ना, आणि खाली काय टाकायचं टाकून मूर्ती फिट करून घ्या। कळस सध्या मध्ये ठेवा, कुठं मध्ये ठेवा।